नमो नमः। प्रिय बालका, वयं जन्त स्त्रीलिंग प्रकरणं पठितवन्तः। सम्प्रति वयं हलन्त स्त्रीलिंग प्रकरणं पठिष्यामः। सूत्रमस्ति नहोध नहोध। सूत्रवृत्तिः नहो हस्य ध स्याज्झलि पदान्ते च। सूत्रार्थः नः शब्दे यो हकारः तस्य धकारादेशः स्यात् झलि परे तथा च पदान्ते। हिंदी अर्थ है, नः शब्द में जो हकार है उसके स्थान पर धकारादेश होता है। झल प्रत्यय पर में रहते तथा पदांत में। रूप सिद्धि अस्ति उपानत। उपपूर्वक नः धातु क्विप प्रत्यय सर्वापहारी लोपे। सर्वापहारी लोपे अर्थात क्विप प्रत्यय से संपूर्ण से लोपे। उपनः नहि वृत्ति वृषि विधि रुचि सहित निषु कौ इति सूत्रेण उपपद दीर्घे अर्थात उप इत्यस्य स्थाने उपा नः प्रातिपदिकात् सुप्रत्यय सुप्रत्यय से हलंग्यादि लोपे अर्थात सुप्रत्यय से लोपे। नहोध इति सूत्रेण हकारस्य स्थाने धकारे उपानध इति। झलाम जजोन्ते इति सूत्रेण धकारस्य स्थाने दकारे उपानद इति। वावसाने इति सूत्रेण विकल्पेन दकारस्य स्थाने तकारादेशे अर्थात चर्त्वे उपानत इति रूपम सिद्धम। विकल्पाभावे अर्थात चर्त्वाभावे उपानत इति रूपद्वयम सिद्धम। अवगतम? अग्रे अस्ति उपानत्सु। उपानः उपपूर्वक न धातु क्विप प्रत्यय सर्वापहारी लोपे उपपद दीर्घे उपानः इति। प्रातिपदिकात् सप्तमी विभक्ति बहुवचने सुप प्रत्यय। नहोध इति सूत्रेण हकारस्य स्थाने धकारादेशे हकारस्य स्थाने धकारादेश उपानध सु खरीच इति सूत्रेण नित्य चर्त्वे अर्थात धकारस्य स्थाने तकारे उपानत्सु इति रूपम सिद्धम। अस्तु। अग्रे रूप सिद्धि अस्ति उष्णिक। उष्णिक नाम छंदो विशेष उत्पूर्वकात् स्निह मूल धातु अस्ति स्निह क्विप निपातनात् सिद्ध से उष्णिह शब्द से प्रातिपदिक संज्ञायाम
उष्णी है धन सु। क्वीन प्रत्ययस्य कुहु इति सूत्रेण हकारस्य स्थाने कुत्वेन घकारे, अर्थात हकारस्य स्थाने घकारे। झलाम जसोन्ते इति सूत्रेण जसत्वे, अर्थात घकारस्य स्थाने गकारे। वावसाने इति सूत्रेण विकल्पेन चर्त्वे, चर्त्वे अर्थात गकारस्य स्थाने विकल्पेन ककारे। उष्णिक इति चर्त्वा भावे उष्णिक इति रूपद्वयं सिद्धम्। उष्णिभ्याम्, उष्णीः शब्दात् प्रातिपदिकात् तृतीया विभक्ति द्विवचनेभ्यां प्रत्यय स्वादिश सर्वनाम स्थाने इति सूत्रेण पद संज्ञायां पदान्तत्वात् कुत्वेन हकारस्य घकारे, अर्थात क्वीन प्रत्ययस्य कु इति सूत्रेण हकारस्य स्थाने घकारे। झलाम जसोन्ते इति सूत्रेण घकारस्य स्थाने घकारे। उष्णिभ्याम् इति सिद्धम्। अग्रे अस्ति द्यौ। अत्र द्यौ शब्दात् प्रातिपदिकात् प्रथमा विभक्ति एकवचने सुप्रत्यय अनुबंध लोपे दिव धन स दिव औत इति सूत्रेण वकारस्य स्थाने औ आदेशे औत्वे दि औ स इति जाते। इको यणचि इति सूत्रेण इकारस्य स्थाने यकारे यणि द्यौ स सस्य रुत्वे विसर्गे द्यौ इति रूपम सिद्धम्। अग्रे चलामः। चतस्रः स्त्रीत्व विवक्षायां चतुर्शब्दात् प्रथमाया बहुवचने जस प्रत्यय अनुबंध लोप चतुर्धन जस अनुबंध लोप चतुर्धन अस त्रिचतुरो स्त्रियां तिसरी चतस्री इति सूत्रेण चतुर स्थाने चतस्री आदेश यणि सस्य रुत्वे विसर्गे चतस्रः इति रूपम सिद्धम्। अत्र विसर्गे अत्र गकारस्य अभाव त्रुटि अस्ति अत्र। अस्तु अग्रे चलामः। चतस्रीणां चतुर्शब्दात् षष्ठी विभक्ति बहुवचने आम प्रत्यय त्रिचतुरो स्त्रियां तिसरी चतस्री इति सूत्रेण चतुर स्थाने चतस्री आदेशे अचिररित इति सूत्रेण रेफादेशं तम प्रबाद्ये नुम चिर त्रित्वत् भावेभ्यो नुट पूर्व विप्रतिषेधेन इति वार्तिक नियमात् नुटि। चतुर चतस्री धन न आम नामी
इति दीर्घं प्राप्यते, किन्तु न तिस्री चतस्री इति सूत्रेण निषेधे रीवर्णान्यस्य णत्वं वाच्यम् इति वार्तिकेण णत्वे चतस्रीणाम् इति रूपं सिद्धम्। अग्रे सूत्रमस्ति यः सौ सूत्रवृत्तिः इदमो दस्से यह स्यात् सौ। सूत्रार्थः सुविभक्ति परतः इदं शब्दस्य यो दकारः तस्य स्थाने यादेशः। अस्य सूत्रस्य उदाहरणम् अस्ति इयम्। रूप सिद्धि पश्यामः। इयम् इदं शब्दात् प्रातिपदिकात् प्रथमा विभक्ति एकवचने सुप्रत्यय तेदादि नाम इति सूत्रेण मकारस्य अत्वे प्राप्ते तं प्रबाद्ये इदमोमः इति सूत्रेण मस्य मकार एव। ये सौ इति सूत्रेण दकारस्य स्थाने यकारे इयं स हलङ्ग्यादि लोपे इयम् इति रूपं सिद्धम्। अग्रे अस्ति अनया। इदं शब्दस्य प्रातिपदिकसंज्ञायां टा विभक्तौ तेदादि नाम मस्य अत्वे अतो गुण इति पररूपे इद आ इति जाते। स्त्रीत्व विवक्षायां टा प्रत्यय अका सवर्ण दीर्घे इति सूत्रेण सवर्ण दीर्घे इदा आ इति स्थिते। अनाप्यकः इति सूत्रेण इद भागस्य अनादेशे। आंगी चाप इति सूत्रेण एत्वे एचो अयवायाव इति सूत्रेण अयादेशे अनया इति रूपं सिद्धम्। अग्रे अस्ति अस्याः। इदं शब्दात् प्रातिपदिकात् नसि षष्ठी विभक्ति एकवचने नसि अनुबंध लोप अस् तेदादीनाम् इति अत्वे अतो गुणे इति पररूपे अजादितष्टाप् इति सूत्रेण टा प्रत्यय अकसवर्ण दीर्घे इति सूत्रेण सवर्ण दीर्घे सर्वनाम षाड्ह्रस्वश्च इति सूत्रेण षाडागमे ह्रस्वे च कृते। षाड् आगम धन ह्रस्वे अपि कृते। हलि लोपः इति सूत्रेण इद भागस्य लोपे पुनः सवर्ण दीर्घे सस्य ऋत्वे विसर्गे च अस्याः इति रूपं सिद्धम्। अग्रे अस्ति स्या इत्यत्र त्यज शब्द अस्ति।
प्रातिपदिकात् सुविभक्तौ तेदादीनां दकार अत्वे अतो गुणे इति पररूपे स्त्रीत्व विवक्षायां तापि सवर्ण दीर्घे तदो स सावन्त्ययो इति सूत्रेण आदौ स्थितस्य तकारस्य सकारे स्या स हलङ्ग्यादि इति सूत्रेण सुलोपे स्या इति रूपं सिद्धम्। अग्रे चलामः। वाक्षु वाच शब्दात् प्रातिपदिकात् सप्तमी विभक्ति बहुवचने सुप्रत्यय स्वादि सर्वनाम स्थाने इति सूत्रेण पद संज्ञायां कुत्वे आदेश प्रत्ययो इति सूत्रेण सकारस्य स्थाने सकारे क स संयोगे क्षत्वे वाक्षु इति सिद्धम्। अग्रे अस्ति आपः। अत्र अप शब्द अस्ति। अप शब्द नित्ये बहुवचनान्त अस्ति। अप शब्दात् जस् प्रत्यय अनुबंध लोपे अपत्रेन्त्री च इति सूत्रेण अपः इत्यत्र अकारस्य दीर्घे आपः धन स सस्य ऋत्वे विसर्गे च आपः इति रूपं सिद्धम्। अग्रिम सूत्रमस्ति अपोभि। अपस्तकारः स्यात् भादौ प्रत्यय परे। सरलार्थ अस्ति बकारादि प्रत्यय परे अंगरूपस्य अपः पकारस्य स्थाने तकारादेशः स्यात्। अर्थात पकारस्य स्थाने तकारादेशः भवति। रूप सिद्धि अस्ति अद्भि। अपशब्दात् तृतीया बहुवचने भिस् प्रत्यय अपोभि इति सूत्रेण पकारस्य स्थाने तकारादेशे जलाम जसोन्ते इति सूत्रेण तकारस्य स्थाने जसत्वेन दकारे अद्भिस् सस्य ऋत्वे विसर्गे कृते अद्भि इति रूपं सिद्धम्। अग्रे सिद्धि अस्ति दिक् दिक् इत्यत्र दिस् धातो ऋत्विक् दद्रिक् सृक् उष्णिक् अंचु युजु कृञ्चाम च इत्यनेन क्वीन प्रत्यय से सर्वापहारी लोपे दिस् शब्दात् प्रातिपदिकात् प्रथमा विभक्ति एकवचने सुप्रत्यय तस्यापि हलङ्ग्यादि लोपे दिस् इति। व्रश्च भ्रश्च सृज मृज इत्यादिना सूत्रेण सकारस्य स्थाने षकारे मूर्धन्य सकारादेशे जसत्वेन दकारे जलाम जसोन्ति इति सूत्रेण सकारस्य स्थाने डकारे क्वीन प्रत्ययस्य कु इति सूत्रेण कुत्वेन डकारस्य स्थाने गकारे तत्र वावसाने इति सूत्रेण विकल्पेन
चर्त्वे अर्थात गकारस्य स्थाने ककारे दिक् इति चर्त्वा भावे दिक् इति रूपं सिद्धम्। अग्रे अस्ति सजुः इत्यत्र सजुः शब्दात् प्रातिपदिकात् प्रथमा विभक्ति एकवचने सुप्रत्यय हलङ्ग्यादि लोपे सजुस् सस्जुषोरु इति सूत्रेण सस्य ऋत्वे अनुबंध लोपे बोरूपधाया दीर्घिक इति सूत्रेण उकारस्य दीर्घे सजुषः सस्य ऋत् विसर्गे सजु इति रूपं सिद्धम्। अग्रे अस्ति आशीर्भ्याम् इत्यत्र आशी शब्दात् प्रातिपदिक संज्ञायां भ्याम प्रत्यय स्वादि सर्वनाम स्थाने इति सूत्रेण पद संज्ञायां सत्वस्य असिद्धत्वात् सस्य ऋत्वे बोरूपधाया दीर्घी इति सूत्रेण दीर्घे आशीर्भ्याम इति रूपं सिद्धम्। अग्रे अस्ति अमु इत्यत्र अधः शब्दात् प्रातिपदिकात् अविभक्तौ अत्वे पररूपे च अद् औ इति जाते इति अवस्थायां टापि सवर्ण दीर्घे प्रथमयो पूर्व सवर्ण इति सूत्रेण पूर्व सवर्ण दीर्घे अद्सो असेर दादु दोम इति दकारस्य मकारे आकारस्य च उत्वे अमु इति रूपं सिद्धम्। अमुभ्याम् अधः शब्दात् भ्याम प्रत्यय तेदाद्यत्वे अतो गुणे पररूप टाप प्रत्यय सवर्ण दीर्घे अद्सो असेर दादु दोम इति सूत्रेण उत्वे मत्वे च कृते अमुभ्याम् इति रूपं सिद्धम्। अमुस्सै इत्यत्र अधः शब्दात् चतुर्थी विभक्ति एकवचने ने विभक्तौ अनुबंध लोपे अत्व पररूप टाप सवर्ण दीर्घे सर्वनाम्न षाड् इति सूत्रेण षाट् आग्ने आपो च ऋष्वे कृते वृद्धि रेचि इति सूत्रेण वृद्धौ कृते अदस्यै इति स्थिते अद्सो असेर दादु दोम इति सूत्रेण उत्वमत्वे च कृते आदेश प्रत्ययो इति सत्वे कृते अमुष्यै इति रूपं सिद्धम्। अस्तु, नमो नमः, पुनर्मिलामः।